ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं
पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं
पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं
पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं
पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं
पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं
हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं
पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं
पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं
हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं
पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं
हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं
पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् ॐ हरं हरिं हरिश्चन्द्रं हनुमन्ते हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्।